ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नीललोहितमाञ्जिष्ठपत्रवर्णैः सितासितैः नीललोहितमाञ्जिष्ठपत्रवर्णैः स्वभावविहितैश्चित्रैर्धातुभिः समलङ्कृतम् धातुभिः समलङ्कृतम् మొత్తం శ్లోకం ఒకసారి చెప్పండి. नीललोहितमाञ्जिष्ठ पत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैर्धातुभिः समलङ्कृतम्। पदविभागः नीललोहितमाञ्जिष्ठ नीललोहितः न तत्र पदं किमस्ति पश्यतु एकवारं किं विभक्त्यन्तं दृश्यते तृतीय बहुवचन एवं तर्हि तावत्पर्यन्तम् एकमेव पदम् नीललोहितमाञ्जिष्ठपत्रवर्णैः सितासितैः अनन्तरं स्वभावविहितैः चित्रैः धातुभिः समलङ्कृतम्। अत्र तलं तिष्ठन् तलम् इति अध्याहर्तव्यं समलङ्कृतं किमित्युक्तौ तलं तलं तिष्ठन् इति अध्याहृत्य वक्तव्यमस्ति। तर्हि तलं तिष्ठन् नाम तले तिष्ठन् इत्यर्थः। तलं नाम प्रदेशः इत्यर्थः। भूतलम् इत्युच्यते खलु तद्वत्। तर्हि तलमित्यस्य समलङ्कृतम् इति विशेषणम्। तर्हि प्रश्नः किमायाति? केन समलङ्कृतं नो चेत् कैः समलङ्कृतं? केन अथवा कैः। तर्हि प्रकृते कः किमस्ति विशेषणं तत्र? विशेष्यं किमिति? ओ विशेष्यं धातुभिः समलङ्कृतं। तर्हि कीदृशैर्धातुभिः इति सर्वं विशेषणं वक्तव्यम्। स्वभावविहितैः चित्रैः धातुभिः। इतोपि नीललोहितमाञ्जिष्ठपत्रवर्णैः सितासितैः धातुभिः। तर्हि नीललोहितमाञ्जिष्ठपत्रवर्णैः सितासितैः स्वभावविहितैः चित्रैः धातुभिः समलङ्कृतं तलं तिष्ठन्। अवगतम्? तर्हि अत्र आदौ नीललोहितमाञ्जिष्ठपत्रवर्णैः इदानीं धातुभिः समलङ्कृतं तलं तिष्ठन् नाम किं? धातुभिः इत्यनेन धातुशब्देन अत्र मिनरल्स् इति उच्यते खलु।
तत्र भौतिकधातवः अत्र अभिप्रेताः। नाम ये भूमितः उत्पद्यन्ते ते धातवः। तर्हि तादृशधातुभिः समलङ्कृतं सम्यक् अलङ्कृतं यत् तलमस्ति, तलं नाम प्रदेशः, तत्र तादृशप्रदेशे तिष्ठन् आबभौ इति अग्रे अन्वयः भवति। नाम तत्र तिष्ठन् आसीत् इति हनुमान्। तर्हि धातवः कथं भूताः इत्युक्तौ ज्ञायते एव खलु, ईच एंड एवरी मिनरल विल हैव डिफरेंट कलर, एवं खलु। तर्हि ते कथमासन्, नीललोहित माञ्जिष्ठ पत्रवर्णैः, पत्रवर्णाः ते धातवः। नीलं नाम ज्ञायते ब्लू कलर, लोहितं नाम रक्तं, माञ्जिष्ठम् इत्यस्य पीतं येलो, पत्रशब्देन अत्र हरितवर्णः नाम ग्रीन्। तेषां वर्णैः नाम अत्र बहुव्रीहिः, तादृश वर्णयुक्ताः धातवः आसन् इति। एवमेव सिता असितैः, सितशब्देन वस्तुगत्या श्वेतवर्णः इत्युच्यते। अत्र स्वच्छम् इत्यपि अर्थः स्वीकर्तुं शक्यते। स्वच्छं नाम ट्रान्स्परेंट इति यद्युच्यते खलु, तदपि सितम् इत्युच्यते कदाचित्, तथापि स्वीकर्तुं शक्यते। अथवा किं श्वेतवर्णयुक्तैः इति, असितैः नाम तेन प्रकाशितैः इति, सितवर्णेन प्रकाशितैः इत्यर्थः, नाम श्वेतवर्णेन विशिष्टैः इति अर्थः। अनन्तरं स्वभावविहितैः, स्वभावविहितः इत्यस्य प्रकृते ते तत्र स्वभावतया सन्ति इति अभिप्रायः। तत्र यः कोऽपि आगत्य तत्र स्थापितवान् इति न, स्वभावविहितैः चित्रैः, चित्रैः इत्यनेन मल्टी कलर, चित्रविचित्रम् इत्युच्यते खलु, तथा तथा ये धातवः सन्ति तादृश धातुभिः समलङ्कृतं सम्यक् अलङ्कृतं यत् तलं नाम प्रदेशः, तादृश प्रदेशं तिष्ठन् नाम तादृश प्रदेशे तिष्ठन् आसीत् इति तत्र अर्थः। అంటే ఇక్కడ చెప్తున్నారు కదా ఇందాక వెళ్తున్నట్టుగా, సో ఎక్కడ ఉన్నారు అని అంటే కనుక ఆ ప్రదేశాన్ని ఇప్పుడు వర్ణిస్తున్నారు అంటే। తర్హి శబ్దానాం एकवारं के के शब्दाः सन्ति इति किमन्तं समासमपि समासं तु अनन्तरम् आदौ शब्दानां भवति। अस्तु, अकारान्त पुल्लिंग नीललोहित माञ्जिष्ठ पत्रवर्ण शब्दस्य तृतीय बहुवचनं सितासित अकारान्त पुल्लिंग सितासित शब्दस्य तृतीय बहुवचनं स्वभावविहितैः अकारान्त पुल्लिंग स्वभावविहित शब्दस्य तृतीय बहुवचनं चित्रैः अकारान्त पुल्लिंग चित्रशब्दस्य तृतीय बहुवचनं धातुभिः उकारान्त पुल्लिंग धातु शब्दस्य तृतीय बहुवचनं समलङ्कृतं इदं कस्य विशेषणमस्ति? तलमित्युक्तम्। आम्, तलमिति नपुंसकलिङ्गे। सो अकारान्त नपुंसकलिंग समलङ्कृत शब्दस्य तलं तिष्ठन् इत्युक्तम्। तलं तिष्ठन्, सो प्रथम एकवचनं। तलं तिष्ठति नास्ति, हनुमान् तिष्ठन् अस्ति। हनुमान् तलं तिष्ठन्।
द्वितीया एकवचन। समासः वक्तुं शक्यते वा? आम्। नीललोहितमाञ्जिष्ठपत्रवर्णैः नीललोहितं च नीलमिति भिन्नं लोहितमिति नीलं च भिन्नं। लोहितं च माञ्जिष्ठं च नीललोहितमाञ्जिष्ठाः। न न न, एकवारं पश्यतु। पत्रशब्दस्यापि अर्थः उक्तः खलु? आहत्य तेषां सर्वेषां द्वन्द्वसमासः आदौ। हरितवर्णः न न न, नीलञ्च लोहितञ्च माञ्जिष्ठञ्च पत्रञ्च नीललोहितमाञ्जिष्ठपत्राणि। नीललोहितमाञ्जिष्ठपत्राणि। तादृश पत्राणां वर्णः इव वर्णः येषां ते। अस्तु, अवगतं वा? नीलञ्च लोहितञ्च माञ्जिष्ठञ्च पत्रञ्च नीललोहितमाञ्जिष्ठपत्राणि नीललोहितमाञ्जिष्ठपत्राणां वर्णः इव वर्णः येषां ते। अस्तु, अवगतं वा? किमर्थम् इत्युक्तौ वस्तुगत्या माञ्जिष्ठशब्दस्य मञ्जिष्ठशब्दः उच्यते खलु? मञ्जिष्ठस्य सम्बद्धः माञ्जिष्ठः अथवा माञ्जिष्ठम्। इदं वस्तुगत्या मञ्जिष्ठशब्दस्य अर्थः कः इत्युक्तौ टर्मरिक्, पसुपु कोम्मु उंटुंदी कदा। अतः एव तमिळ् भाषायां मञ्जल् इति उच्यते। तस्य टर्मरिक् यद् भवति तस्य मञ्जल् इति संज्ञा। तर्हि तस्य वर्णः तत्रैव भवति खलु। माञ्जिष्ठवर्णः मञ्जिष्ठे भवति, पत्रस्य वर्णः पत्रे भवति। लोहितशब्दस्य वस्तुगत्या रुधिरमित्यप्यर्थः। तर्हि रुधिरस्य वर्णः रुधिरे भवति। अतः किम् उच्यते? तेषां वर्णः वर्णसदृशः वर्णः एव एतेषाम् अस्ति। तेषां वर्णः धातुषु नैव भवितुमर्हति खलु। तर्हि तेषां वर्णसदृशः, अतः वर्ण इव वर्णः येषां ते इति बहुव्रीहिः। तर्हि अत्र के समासाः आगताः? आदौ द्वन्द्वसमासः, आदौ द्वन्द्वं, तदुत्तरं बहुव्रीहिः। अग्रे वर्णैः सितासितैः। एतदपि द्वन्द्वेन खलु? न न, अर्थः कः इति स्मर्यताम्। सितः इत्युक्ते श्वेतवर्णः, स्वच्छम् अथवा श्वेतवर्णः। तद् युक्तः इति मया उक्तम्। आसितः इत्युक्ते असितः इति वक्तुं शक्यते। आसितः इत्यपि असितः वा? अस्तु। असितः इत्युक्ते इत्युक्ते सितात् प्रकाशयति इति। सितेन असितः सितास्तः। अस्तु अस्तु। नाम तद्युक्तः नाम तेन युक्तः इति भवति खलु, अथवा तेन प्रकाशितः। अतः तृतीया तत्पुरुषः। अस्तु। स्वभावविहितैः। स्वभावविहितैः इत्युक्ते वर्णः नास्ति इत्यर्थः वा? ते सहजतया सन्ति तत्र। स्वभावेन विहिताः इति आगच्छति अत्र। स्वभावेन विहिताः। तर्हि तृतीया तत्पुरुषः।
अग्रे कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः यक्ष किन्नर गंधर्वैर्देवकल्पैश्च पन्नगैः यक्षकिन्नरगन्धर्वैर् दवकल्पैश्च दे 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 सम्यक् पश्यतु ओ तत्र दे यक्षकिन्नरगन्धर्वैश्देवकल्पैश्च देव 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 कल्पैश्च पन्नगैः देवकल्पैश्च पन्नगैः पुनः कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैश्च पन्नगैः पदच्छेदः कामरूपिभिः सम्यक् पश्यतु आविष्टं अभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैः च पन्नगैः अत्रापि समलंकृतं तलं तिष्ठन् इति अंशः अध्याहर्तव्यः तर्हि कथं भवति अन्वयः समलंकृतं कैः समलंकृतं पन्नगैः समलंकृतं कीदृशैः कामरूपिभिः सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैः पन्नगैः समलंकृतम् अत्र वस्तुतः आविष्टम् इति पूर्वं समलंकृतम् इति स्वीकृतं खलु तत् स्थाने तस्य विशेषणतया आविष्टम् इति स्वीकर्तुं शक्नुमः आविष्टं पन्नगैः आविष्टमिति आविष्टं तलं समलंकृतमिति मास्तु यतः अत्र आविष्टमित्यस्ति खलु अतः आविष्टं तलं तिष्ठन् इति भवति कथम् इति चेत् अभीक्ष्णम् इति तस्य क्रियाविशेषणम् अभीक्ष्णम् आविष्टं तलं तिष्ठन् इति तर्हि अन्वयः कथं भवति कामरूपिभिः सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः अभीक्ष्णम् आविष्टं तलं तिष्ठन् पुनः भवान् वदतु एकवारं कामरूपिभिः सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः अभीक्ष्णम् आविष्टं तिष्ठन् तले इति तलं तिष्ठन् तलं तिष्ठन् तर्हि तत् तलं पुनः कथम् आसीदिति अत्र उच्यते किमिति कामरूपिभिः सपरिच्छदैः यक्षकिन्नरगन्धर्वैः यक्षकिन्नरगन्धर्वाः इति जीवविशेषाः ज्ञायन्ते खलु यक्षाः किन्नराः गन्धर्वाः ते इतोपि मनुष्यापेक्षया उत्कृष्टाः जीवाः इति कथ्यन्ते ते कथं भूताः ते कथं भवन्ति कामरूपिणः कामरूपिभिः तैः ते कामरूपिणः
कामरूपं नाम किं यथेष्टं रूपं ते धर्तुम् अर्हन्ति तेषाम् इच्छा भवति इदानीं त्वत्सदृशः भवेम इति भवति चेत् ते तव रूपमपि तव रूपेपि भवितुम् अर्हन्ति इति अनन्तरं ते सपरिच्छदाः आसन् परिच्छदः नाम परिवारः सपरिच्छदैः नाम सपरिवारम् इति अर्थः सपरिवारं कामरूपिणः यक्षकिन्नरगन्धर्वाः तत्र आसन् एवं अन्ये के आसन् तत्र इत्युक्तौ देवकल्पैश्च पन्नगैः देवकल्पाः नाम देवसदृशाः नाम देवाः न किन्तु कल्पप् इति उच्यते अत्र प्रत्ययः कल्पः इति नाम तत्सदृशः इत्यस्मिन् अर्थे అంటే దేవుళ్ళు లాంటి వాళ్ళు అంటాం కదా देवकल्पाः पन्नगः पन्नगः नाम कः सर्पः नाम इदानीं ये राजाः भवन्ति सर्पराजाः इति उच्यन्ते खलु यथा वासुक्यादयः तादृशाः सर्पाः तैः अभीक्ष्णं नाम नित्यम् अभीक्ष्णं नाम नित्यम् आविष्टम् आसीत् तैः नित्यं तत् प्रदेशः तैः युक्तः आसीत् नाम ते सर्वेपि नित्यं तस्मिन् प्रदेशे आसन् इत्यभिप्रायः तादृशप्रदेशे तिष्ठन् आसीत् हनुमान् इति अत्र उच्यते तर्हि शब्दाः कामरूपिभिः नकारान्त पुल्लिंग रूपिण शब्दस्य तृतीया बहुवचनं कस्य शब्दस्य कामरूपिण अग्रे आविष्टम् अकारान्त नपुंसकलिंग आविष्ट शब्दस्य द्वितीया एकवचनम् अभीक्ष्णं क्रियाविशेषणं क्रियाविशेषणः अव्ययम् क्रियाविशेषणानां कर्मत्वं क्लीबता च द्वितीय नपुंसकलिंग द्वितीय एकवचनं भवति ओ नपुंसकलिंग द्वितीय एकवचनं सपरिच्छदैः अकारान्त पुल्लिंग सपरिच्छद शब्दस्य तृतीया बहुवचनं यक्षकिन्नर गन्धर्वैः यक्षकिन्नर गन्धर्व अकारान्त पुल्लिंग यक्षकिन्नर गन्धर्व शब्दस्य तृतीया बहुवचनं देवकल्पैः अकारान्त पुल्लिंग देवकल्प शब्दस्य तृतीया बहुवचनं पन्नगैः अकारान्त पुल्लिंग पन्नग शब्दस्य तृतीया बहुवचनं तर्हि अत्र किं समासः कामरूपिभिः कामरूपिणः इत्युक्ते అంటే వాళ్ళకి ఎట్లాంటి రూపం అయినా ధరించొచ్చు అని కదా సో రూపం సో కామం రూపం येषां ते कामरूपिणः आविष्टं तैः कामरूपिभिः आविष्टमिति तत्र इदं किमपि नास्ति सपरिच्छदैः सपरिच्छदः परिच्छदेन सह सपरिच्छदः तैः सपरिच्छदैः अनन्तरं यक्षकिन्नर गन्धर्वाः यक्षाश्च किन्नराश्च गन्धर्वाश्च यक्षकिन्नर गन्धर्वाः तैः यक्षकिन्नर गन्धर्वैः देवानां कल्पाः
देवकल्पाः तैः देवकल्पैः पन्नगैः पन्नगैः इति पन्नं गच्छन्ति इति पन्नगाः। पन्नं गच्छन्ति इति पन्नगाः। तत्र अथवा पद्भ्यां गच्छन्ति इति वा पन्नगाः इत्यपि वा वक्तुं शक्यते। नाम पन्नं नाम अधः गच्छन्ति नाम भूमौ नाम भूमिं संस्पृश्य गच्छन्ति इत्यर्थः। अथवा पद्भ्यां नाम तेषां पादानि नाम किमपि न भवन्ति, तथापि ते तथा नाम अभिप्रायः कः इत्युक्तौ भूमिं संस्पृश्य गच्छन्ति ये ते पन्नगाः इति। समाप्तम्। एतादृशं तलं तिष्ठन् आबभौ इति अग्रे भविष्यति, अग्रे तस्य समन्वयः भवतु, तत्रैव स्थापयामः।